ओम मुनित्रयं नमस्कृत्य दुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र अव्ययप्रकरणे भवामः। प्रकरणस्यास्य अस्माकं क्रमे तत्र तृतीयः पाठः गतपाठः प्रवृत्तः। अस्मिन् तृतीये पाठे तत्र नाम आकृतिगणः भवति स्वरादिगणः इति यद् मूले उक्तम्। एवं जातीयानि अन्यानि अपि अव्ययानि अत्र अस्माभिः अन्तर्भावयितुं शक्यन्ते इति यदुक्तं तदङ्गत्वेन कानिचन ग्रन्थस्य मूले अनुक्तान्यपि अव्ययानि तत्र आकृतिगणत्वेन अत्र दृश्यन्ते अथवा गणपाठभेदेनापि यानि अव्ययानि दृश्यन्ते तेषाम् अव्ययानाम् अर्थसहितं कथनं व्याख्यात्रा तत्र क्रियमाणम् आसीत्। तत्र झटिति द्राक् तरसा सुष्ठु दुष्ठु सु आह कु अंजसा मिथु अस्तं स्थाने ताजक चिराय चिररात्राय चिरस्य चिरं चिरेण चिरात् वरम् आनुषक अनुषक अमेनः सुदि वदि इत्यादीनि तत्र अव्ययानि अस्माभिः पठितानि। तदनन्तरं स्वरादिनिपातमव्ययं तत्र निपातानामपि अव्ययत्वं भवति। अतः तत्र प्राग्रीश्वरान्निपाताः इत्यत्र प्रथमतया एव चादयो सत्त्वे नाम चादिगणपठिताः ये वर्तन्ते शब्दाः ते निपातसंज्ञकाः भवन्ति इति कृत्वा चादिगणः एव पठितुमारब्धः ग्रन्थकारेण व्याख्यात्रा च। तत्र च चा ह अह एव एवं नूनं शश्वत् युगपत् भूयस् कूपत् सूपत् कुवित् नेत् चेत् चण कच्चित् किञ्चित् यत्र नः हन्त माकिः माकिं नकिः आकिं नकिं। तदनन्तरं मां नै एतावत्पर्यन्तानि अव्ययानि अस्माभिः चादिगणे निपातत्वेन पठितानि यानि सन्ति तेषाम् अर्थसहितः कश्चन विमर्शः अत्र कृतः। एवं खलु। ततः तत्र नै स्नयोः विषये न माङ्नयः स्नै इति न क्षन्तव्यः माङ्नयः विषये कश्चन विचारः गतपाठस्य अन्ते व्याख्यायाम् अस्माभिः क्रियमाणः लक्षितः। तत्र उक्तं माङ्नयौ नाम मूले माङ् अपि च नञ्यः उक्तः वर्तते। तद्विषये कथितं स्वरादिषूक्तौ नाम स्वरादिगणे अपि एतौ उभौ उक्तौ स्तः। तर्हि चादिषु कुतः कथयति अन्यतरत्र पाठः इति युक्तं नाम क्वचिदेकत्रैव पाठः भवतु उभयत्र पाठस्तु व्यर्थ एव इति उक्तं। तदनन्तरम् उक्तं न च निपातस्वरार्थः इह पाठः इति वाच्यं नाम निपाताश्रितः यः स्वरः सः अत्र प्रवर्तेत इति न च वक्तव्यं। कुतः तत्र उच्यते फिषोन्त उदात्तः इत्येव तत्सिद्धेः। एवं खलु। नाम तत्र फिषोन्त उदात्तः इत्यनेन एव मां मा इत्यनयोः अपेक्षितः स्वरः सिद्धः भवति। तदिदं च फिट् सूत्रम् अस्माभिः अग्रे पठिष्यते तदा एव स्पष्टी भविष्यति विषयः। अतः निपातस्वरः अत्र अपेक्षितः इत्येतदर्थं प्रकृते
चादिगणे अपि माङ्नयं पठनीयम् इति अपेक्षा नास्ति। क्वचिदेकत्र पठ्यते चेदलम्। निपातस्वरः भिषोन्त उदात्त इत्यनेनापि लप्स्यते यदि स्वरादौ एव पाठः क्रियते। निपातेषु पाठः क्रियते तर्हि उदात्तस्वरः निपातत्वादपि अत्र लब्धः भविष्यति। तच्च मया उक्तमेव, नाम स्वरविषये अस्माभिः अन्ते पठिष्यते, ग्रन्थान्ते। एवं खलु? अतः तं तु विषयं वयं बुद्धौ स्थापयामः। सद्यः तु उभयत्र पाठः न क्रियते चेदपि इष्टसिद्धिः भवति इति एतावान् विषयः गतपाठे पठितः। अयञ्च अस्माकं क्रमे तत्र प्रकरणस्य अस्य तृतीयः पाठः सम्पन्नः। अधुना तावत् अस्य प्रकरणस्य चतुर्थः पाठः, नाम अव्ययप्रकरणस्य चतुर्थः पाठः अस्माकं क्रमे आरब्धो भवति। तत्र कथयति अग्रे, नाम तदेव माङ्नयोः विषये एव काचित् चर्चा व्याख्यात्र क्रियमाणा अस्ति। अतः पश्यामः एकवारं किं कथयति चेत्, न च सत्त्ववचनत्वे अपि अव्ययत्वार्थं स्वरादिपाठः इति वाच्यम्। एवं खलु? नाम सत्त्ववचनत्वे अपि, नाम अत्र तु असत्त्वे इति उच्यते खलु, चादयो सत्त्वे। अतः सत्त्ववचनत्वम् अपि यदा एतेषां भवति, एतयोः द्वयोः भवति, तदा अपि अनयोः अव्ययत्वं भवतु इत्येतदर्थं स्वरादिगणे अनयोः पाठः सार्थकतां भजते इति न वक्तव्यं। कुतः न वक्तव्यं कथयति, तथा सति लक्ष्मीवाचकस्यापि मा शब्दस्य अव्ययत्वापत्तेः। एवं खलु? एकः शब्दः वर्तते मा इति, सः अव्ययभिन्नः, परन्तु सत्त्ववाचकः। एवं खलु? सः असत्त्वः नास्ति, सत्त्वभूतः वर्तते, नाम द्रव्य गुणसङ्ख्यादिकं तत्र भवति, लिङ्गसङ्ख्या कारकादिकं तत्र अन्वितं भवति। एवं खलु? अतः यदि तथा सिद्धान्तं कुर्मः, यत् असत्त्वार्थं नाम सत्त्वार्थं, नाम सत्त्ववचनेपि तत्र माङ्नयोः तत्र अव्ययत्वं भवतु, तदर्थं तत्र स्वरादिगणे पाठः कर्तव्यः इति। तथा चेत् मा इति शब्दः लक्ष्मीवाचकः यः वर्तते तस्यापि अव्ययत्वं स्यात्। परन्तु अत्र इतः अग्रे एका मम जिज्ञासा जायते। स्वरादिगणे माङ् यदि ङित् पठितः तर्हि लक्ष्मीवाचकः यः मा शब्दः सः अपि ङित् वा? तथा तु न भवति खलु। तस्य तु स्त्रीलिङ्गवत् रूपाणि भवेयुरेव किल? अतः तथा यदि, तर्हि नाम स्त्रीलिङ्गवत् यदि रूपाणि स्युः तर्हि तु तत्र तदेव नाम तस्य ङित्त्वं न स्यात्। एवं खलु? अतः तदपि चिन्तनीयम्। अतः लक्ष्मीवाचकः यः मा शब्दः सः ङित् वा अङित् वा इति अत्र निर्देशः न कृतः। वस्तुतः ङित् न भवति, सः अङितेव, प्रकारान्तरेण टाबन्तः सः शब्दः व्युत्पादनीयः स्यात्, मा मे माः, एवं रीत्या। एवं खलु? तच्छब्दविषये विशेषः अग्रे क्वचित् वक्ष्यते इति तर्हि द्रक्ष्यामः, अथवा कोशाः द्रष्टव्याः। अतः कथयति अग्रे किं, तस्मात् चादिष्वेव माङ्नयं पाठ्यौ इत्याहुः। नाम इमौ माङ्नयौ यौ स्तः तौ चादिष्वेव पाठ्यौ, नान्यत्र। एवं खलु? चादिगणे एव अनयोः पाठः कर्तव्यः इति। सम्यक्। ततः इति विशेषः कश्चन माङ्नयोः विषये अत्र प्रवृत्तः। एवं रीत्या विचारः भाष्यग्रन्थे अपि अस्ति वा न वा अनयोः अव्यययोः विषये इति तु अस्ति द्रष्टव्यं। सम्यक्।
अग्रे कथयति यावत्तावत् इदं द्वयं साकल्यावधिमानावधारणेषु इति। मूले दत्तमस्ति खलु यावत् तावत् एतद्द्वयं साकल्यार्थे अवध्यर्थे मानार्थे अवधारणार्थे च एतदव्ययद्वयं वर्तते इति भावः। सम्यक्। अतः अत्रापि उदाहरणम् अस्माभिः कर्तुं शक्यते, द्रष्टुं शक्यते। तत्र प्रायशः वयं पठामः अपि, नाम तत्र यावदपि धनराशिः अत्र अस्ति तावदपि धनराशिः मह्यं दीयताम् इति चोरः वदेत्, क्वचित् लुण्ठितुकामः। अवधिविषये अपि भवति, यावत्पर्यन्तम् अहं धावितुं शक्नोमि तावत्पर्यन्तं भवान् धावितुं न शक्नोति, एवं खलु। मानार्थे अस्ति, अवधारणार्थे अपि अस्ति। मानं नाम प्रायः परिमाणविशेषः एव अत्र विवक्षितः वा इति द्रष्टव्यं। मानशब्देन अत्र किं विवक्षितं, यतोहि वाक्यप्रयोगः अत्र न प्रदत्तः वर्तते, अतः अव्ययकोशादयः ग्रन्थाः तत्र द्रष्टव्याः। अवधारणार्थे अपि भवति। अवधारणः नाम निश्चयविशेषः। यावदहम् आगच्छामि तावत् भवान् अत्र तिष्ठतु, अथवा यावत् अहम् अस्मि तावत् कोऽपि मम राष्ट्रस्य हानिं कर्तुं न शक्नोति इति वा अत्र वक्तुं शक्यते। सम्यक्। ततः अग्रे त्वयि विशेषवितर्कयोः मूले अस्ति खलु त्वयि इति। मया त्वयि इत्थम् उच्यते, अथवा मया त्वयि विषयः एकः उच्यते, विशिष्टः विषयः उच्यते, विशेषार्थे इदं प्रयुज्यते। वितर्कार्थे अहं त्वयि चिन्तयामि यदत्र प्रस्तुतः विचारः न तथा सम्यक् इति किमपि वक्तुं शक्यते। ततः द्वयि इति वितर्के प्रयुज्यते। विशिष्टः तर्कः वितर्कः, एवं खलु। द्वयि ईश्वरः निराकारः इति कथयति वेदः, ओं खं ब्रह्म इति सिद्धान्तेन। एवं किमपि तत्र विशिष्टः तर्कः वेदवाचं पुरस्कृत्य कथ्यते, अथवा लोके अपि तादृशः विषयः कदाचित् कथ्यते इति यत्र वितर्कः गम्यमानः भवति तत्र अस्य नाम प्रयोगः, वाक्यप्रयोगः शक्यः कर्तुम्। तदनन्तरं ण्वयि इत्यपि अस्ति। ण्वयि इति पाठान्तरम्, अतः एव बालमनोरमाकारानुरोधेन मूले अपि तत्र कोष्ठके पाठः दत्तः वर्तते ण्वयि इति। द्वयि इत्यस्य एव पाठान्तरत्वेन ण्वयि इत्यपि श्रूयते इति भावः। ततः रै इत्यस्ति अग्रे, कथयति रै दाने अनादरे च इति। रै इति दानार्थे भवति, किञ्च अनादरार्थे अपि भवति। सम्यक्। तत्र रै इति शब्दः दानार्थपरकः इति तु पूर्वमपि अस्माभिः पठितः एव। नाम अयं शब्दोऽपि भवति, अव्ययमपि अस्ति। परन्तु रै इति शब्दः यः वर्तते सः तु धनार्थे वर्तते। इदं यत्तु अव्ययम् ऐकारान्तत्वेन वर्तते तद् दाने अनादरे च अस्ति। रे इति तत्र उत्तरभारते श्रूयते। रे तत्र अर्थात् विशिष्य आदरः न भवति तथा रीत्या सम्बोधने। दक्षिणे श्रूयते रै अत्र क्वचित् श्रूयते, कर्णाटकेषु श्रूयते रै, क्वचित् ऐ इत्यपि शृणुमः। विशिष्य लघु लघु बालानां तत्र ऐ एवं रीत्या सम्बोधनं क्रियते। यद्यपि तत्र आदरानादरः न भवति, परन्तु अस्य तु विशिष्य अनादरे एव प्रयोगः, कस्य, रै इत्यस्य। सम्यक्। ततः
अग्रे श्रौषट् इत्यस्ति। मानवः अत्र कथयति, किं कथयति चेत् वौषट् स्वाहा इदं त्रयं देहविर्दाने क्षन्तव्यः देवः विर्दाने एतत् पूर्वमपि खलु पठितं। वदिष्यति, नाम उभयत्र किमर्थमिदं पठितं वर्तते इत्येतदपि सकारणम् अग्रे वक्ष्यते। सम्यक्, अस्तु। तर्हि प्रकृते किं कथयति, श्रौषट् वौषट् स्वाहा, मूले युगपत्त्रयं पठितं खलु। इदं त्रयं देवहविर्दाने इति पूर्वं पठितमस्माभिः। तत्र कथयति स्वधः पितृदाने, स्वधः इत्यपि पितृदाने भवति, एतदपि पूर्वं पठितमस्ति। तर्हि चादिषु पुनः कुतः पठ्यते इति चेत् कथयति, श्रौषडादीनाम् अनेकाचां त्रयाणां स्वरभेदार्थ उभयत्र पाठः। एवं खलु, चादिषु पठ्यते चेत् निपातत्वं भवति, निपाताश्रितस्वरः अत्र प्रवर्तते। वनव अतः स्वरभेदार्थम् अत्र अनयोः पाठः कृतः। नाम निपाताश्रितस्वरः अपि अपेक्षितः, तदतिरिक्तः स्वरः अपि अपेक्षितः, अतः उभयत्र पाठः इति उच्यते। सम्यक्। तुं तुङ्कारे इति कथयति, तुम् इत्यस्मिन् विषये व्याख्याता तत्त्वबोधिनीकारेण उच्यते तुमिति तुङ्कारे। तुङ्कारो नाम गुरुं तुङ्कृत्य हुङ्कृत्य एवं सः कथयति अधः, नाम तत्त्वबोधिनीकारः कथयनस्य वचनं गुरुं तुङ्कृत्य हङ्कृत्य। तर्हि अयं नाम तुङ्कारार्थः कः इति अस्ति ज्ञेयं। पश्यामः, किं कल्पद्रुमे अस्ति वा इति। तुङ्कारः नास्ति इति चिन्तयामि। अस्तु, इदानीं वाचस्पत्ये कथयामः। वाचस्पत्ये पश्यामः तत्र कथमिदं व्याख्यातमिति। तुङ्कारः नास्ति, अनुस्वारत्वेनापि तुङ्कारः इति न दृश्यते। अस्तु, टीकान्तरमाश्रयेम। एकत्र हिंदी टीकाकारः कथयति, तुम् इति निरादर में प्रयुक्त, नाम निरादरार्थे इदम् अस्ति। एवं खलु। तर्हि व्याख्यात्र यद् उदाह्रियते, किं गुरुं तुङ्कृत्य हुङ्कृत्य, गुरोः पुरतः तुकारम् अधिकतया योजयति, अथवा तुम् इति अधिकतया प्रयुङ्क्ते, अथवा इति, नाम किञ्चित् तत्र विशिष्य आदरभावः न भवति। एवं अथवा तुम् एवं किमपि तादृशकथने इदम् अस्ति। विशेषस्तु अव्ययकोशः द्रष्टव्यः। तुङ्कारे इत्येव उक्तवान् व्याख्यातः, परन्तु अर्थः वक्तव्यः। नाम तुङ्कारः नाम किम् अथवा कः इति वा तत्र किञ्चित् स्पष्टता खलु अपेक्षिता। तत्त्वबोधिनीकारेण किञ्चित् यत्तं, परन्तु पूर्णतया न। अस्तु, भवतु। अनादरार्थे अस्ति इति सद्यः भवतु। हिन्दीभाषायां तुम् इति प्रयुज्यते, परन्तु युष्मच्छब्दार्थे, तत्रापि बहुवचन मध्यमपुरुषस्य, तद् मध्यमपुरुषे एव युष्मच्छब्दः मध्यमपुरुषसम्बद्धः एव किल। अतः कथयति तथा हि, नाम तथा हि इति अव्ययं मूले प्रदत्तं वर्तते खलु। मूले वषटे तदनन्तरम् ओम् अपि पठितं वर्तते। तत्रत्याः विचाराः अपि पूर्ववदेव। अपि च स्वरभेदार्थम् अत्र पाठः अपि कैश्चित् अङ्गीक्रियते इत्यपि वक्तुं शक्यं। सम्यक्। अग्रे कथयति तथा हि निदर्शने, नाम तथा हि इति अव्ययं निदर्शने भवति इति भावः। कोऽपि किमपि निदर्शयितुमिच्छति अथवा निदर्शनपूर्वकं किमपि प्रकटयितुम् इच्छति, वक्तुम् इच्छति, उपस्थापयितुम् इच्छति वा, तादृशे सन्दर्भे इदं तथा हि इत्युच्यते खलु। यथा आयुर्वेदवैद्यः कथयति,
कोरोना रोगस्य आयुर्वेदेन निवृत्तिः सम्भवति। तथा हि अर्थात् निदर्शयामि कथं। तथा हि अमृतवल्लरीरसः तुलसीदलपत्रैः सह क्वथयित्वा पीयते चेत् कोरोना रोगस्य उपशमनं भवति इति तत्र वक्तुं शक्यते। सम्यक्। अग्रे खलु इत्यस्ति, अस्माभिः असकृत् प्रयुज्यते। कथयति निषेधवाक्यालङ्कारनिश्चयेषु इति। नाम एतेषु अर्थेषु इदं प्रयुज्यते। एवं खलु। नाम निषेधार्थम् इदमुच्यते, वाक्यालङ्करणविषये इदमुच्यते, निश्चयार्थे च इदमुच्यते। निषेधार्थे प्रयोगः वस्तुतः विरलः स्यात्, प्रयुञ्ज्महे अपि। यथा कोऽपि कस्यचित् कृते उच्यते, भोः जलम् अतीव अगाधम् अस्ति, त्वं तरणं न जानासि, अतः जले प्रविशति चेत् मरणं प्राप्स्यति। तर्हि तत्र नाम तथा भावभङ्गिं न प्रविशति खलु, अर्थात् न प्रविशेः मरणं तव भविष्यति इति। तत्र निषेधार्थः प्रायः अध्याहारेण अथवा विवक्षया पूरणीयः स्यात् इति चिन्तयामि अहम्। अस्तु। वाक्यालङ्कारनिश्चयेषु, वाक्यालङ्कारे अपि भवति, क्वचित् वाक्यस्य अलङ्करणार्थे तावदेव, वाक्यसौन्दर्यवर्धनाय, अन्यत् किमपि न। निश्चयार्थे तु अस्माभिः असकृत् प्रयुज्यते एव। एवं खलु। भोजनं करिष्यसि वा? करिष्यामि खलु, अथवा करोमि खलु इति। सम्यक्। तदनन्तरं किल इति अस्ति। किल इवार्थे वार्तायाम् अलीके च, एतावत्सु अर्थेषु इदं वर्तते। तत्र इवार्थेपि पश्यन्तु, अस्य प्रयोगः वर्तते। चन्द्रकिलमुखम्, एवं प्रयोगः यद्यपि न श्रूयते, तथापि इवार्थः यदि ग्राह्यः तदा एवं किमपि तत्र प्रयोक्तव्यं खलु। वार्तायां नाम वार्तार्थे अपि प्रयुज्यते। एवं किल कथयामि, नाम एवं वार्तां खलु कथयामि अत्र श्रूयताम् इति भावः। अलीके च, अलीकार्थे अपि भवति। अलीकं वस्तुतः अप्रियम् इत्यपि अर्थो भवति। एकः अर्थः अयमपि अस्ति, मिथ्या, अल्पत्वम्, अप्रियम् इति अन्येपि अर्थाः तत्र अलीकशब्दस्य अस्माभिः दृश्यन्ते। एवं खलु। ततः अग्रे कथयति, अथ इति अव्ययम् अस्ति अग्रे, नाम चादिः अस्ति अग्रे, अथवा निपातः वर्तते। अथो इति अस्ति, अथ इति च अस्ति। प्रायः अथो इत्येतस्मिन् विषये व्याख्यात्रा किमपि न कथयन् अस्ति वा इति भासते। पश्यामः। यतोहि अथ एवं रीत्या आरम्भं कुर्वन् अस्ति। कथयति अथ अयं निपातः मंगल अनंतर आरंभ प्रश्न कार्त्स्न्य अधिकार प्रतिज्ञा समुच्चयेषु। एते अर्थाः अमरकोशं पुरस्कृत्य अस्माभिः स्वरादिषु अपि पठिताः। एवं खलु। अग्रे कथयति अयं स्वरादावपि, नाम अथ इति यदव्ययं वर्तते तत् स्वरादावपि वर्तते इति भावः। कथयति तेन मंगलवाचकस्य सत्वार्थकत्वे अपि अव्ययत्वम् इति। एवं खलु। नाम मंगलवाचकं यद् वर्तते
इदम् अथ इति अव्ययं तस्य सत्त्वार्थकत्वे अपि अव्ययत्वमेव भवति इति भावः। मङ्गलवाचकत्वे सति अस्य सत्त्वार्थकत्वं भवति, मङ्गलेतरार्थे असत्त्ववाचकत्वं भवति। ते के अर्थाः? प्रायः तदेव अनन्तरादयः अर्थाः वा इति भासते। एवं खलु? नाम अभिप्रायः एषः सत्त्वार्थकत्वे सत्यपि अस्य अव्ययत्वं भवतु इति कृत्वा एव स्वरादौ अपि अस्य पाठः वर्तते इति भावः। तथा च श्रीहर्षस्य उदाहरणं ददाति। यथा कुलाचारमथावनीन्द्रजां पुरन्ध्रिवर्गः स्नपयां बभूवताम्। अत्र तदेव यथा कुलाचारम् अथ अवनीन्द्रजाम् इति तत्र अथ इति प्रयुक्तं वर्तते। अत्रत्यं सन्दर्भं यदि वयं पश्यामः श्रीहर्षग्रन्थस्य, तदा अत्र मङ्गलार्थे प्रयुक्तम् इदम् अव्ययं वर्तते इति भावः। तत्र कथयति अग्रे व्याख्याते एतस्य पद्यस्य अभिप्रायमपि कथयति, अस्य काव्यस्य अभिप्रायमपि कथयति व्याख्याता। कथयति अथ स्नपयां बभूव इत्यस्य मङ्गलस्नानं कारयामास इत्यर्थः इत्यस्ति। निपातश्चाथशब्दः इति खलु? अयम् अथशब्दः निपातोऽपि वर्तते। एवं खलु? अस्तु, अग्रे नाम अन्वयमुखेन तत्र श्रीहर्षपङ्क्तिं कथयित्वा तत्र किञ्चित् समन्वयनम् अन्वयमुखेन अपि कृत्वा तदनन्तरं कथयति निपातश्चाथ शब्दः, नाम अयं निपातोऽपि वर्तते। अत एव अत्रापि चादिगणेपि अस्य पाठः कृतः वर्तते खलु। अतः कथयति मृदङ्गादिध्वनिवत् मङ्गलम् इति। मृदङ्गादिध्वनिवत्, मृदङ्गादिध्वनि इकारः लुप्तः वर्तते, सः स्थापनीयः वा इति मम भाति। मृदङ्गादिध्वनिवत् मङ्गलम् इति। एतत् किमादाय उक्तम् इति तु द्रष्टव्यम्। मङ्गललक्षणस्य नाम मङ्गलं नाम किम् इति वा कथयन्नस्ति वा इति द्रष्टव्यम्। तत्र मूले नाम यथा कुलाचारम् अवनीन्द्रजां पुरन्ध्रिवर्गः स्नापयां बभूवताम् इति कथयति खलु। ततः किमुक्तवान्? अथ स्नापयां बभूव इत्यस्य मङ्गलस्नानं कारयामास इत्यर्थः। सम्यक्। तर्हि प्रकृते निपातत्वं कथयन्नस्ति, परन्तु निपातत्वं नास्ति, यतोहि सत्त्वार्थकत्वेपि मङ्गलं भवति इत्येतदर्थम् उभयत्र पाठः अस्य कृतः वर्तते इति। अतः एव तत्र आरब्धवान् खलु। तथा च हर्षः इति कथयति। एवं खलु? तर्हि कारयामास इत्येतदर्थः, नाम हर्षस्य यद् उदाहरणं दत्तं तत्र तस्मिन् उदाहरणे सत्त्वार्थकत्वं वर्तते। कुतः? मङ्गलवाचकत्वात्। कस्य? अथ इति शब्दस्य। मानव अग्रे किमुक्तवान्? निपातश्चाथशब्दः, नाम अयं निपातोऽपि वर्तते। तथा निपातत्वे सति तु अत्र असत्त्वार्थत्वं भवति। तदा मङ्गलार्थः अर्थान्तरत्वेन ग्राह्यः। किं? मृदङ्गादिध्वनिवत् मङ्गलम् इति। मृदङ्गादिध्वनिवत् मङ्गलं यदि स्वीक्रियते तर्हि तत्र सत्त्वार्थकत्वं न गम्यते, असत्त्वार्थकत्वं गम्यते। असत्त्वार्थकत्वे अपि तस्य अव्ययत्वाय चादिगणे तस्य पाठः आश्रयणीयः इति अत्र वक्तुम् इष्टं वर्तते। आम्, इदानीं यदि अयमेव अभिप्रायः, हरिः ओम्, यदि अयमेव अभिप्रायः तर्हि अत्र इतः अग्रे प्रश्नः उत्पद्यते। मृदङ्गादिध्वनिवत् मङ्गलम्, एवं रीत्या मङ्गलत्वं स्वीकारे अथ शब्दस्य अद्रव्यार्थत्वं कथं? किञ्च अथ स्नापयां बभूव इत्यादिषु अथ शब्दस्य द्रव्यार्थकत्वं च कथम् इति द्रष्टव्यं वर्तते। यद्यपि असत्त्वं नाम तदेव लिङ्गसङ्ख्याकारकान्वितत्वं
सत्त्वं लिङ्गसङ्ख्याकारकानन्वितत्वम् अनन्वितत्वं यदा तत्र एवम् अन्वयः न भवति एवं खलु तदा अस्य नाम चादिनां तद् असत्त्वं भवति अथवा कस्यापि असत्त्वं भवति इति नाम अद्रव्यार्थत्वं भवति इति तर्हि एवं रीत्या नाम स्नापयां बभूव इत्यादिषु तत्र सत्त्वार्थकत्वं कथं गम्यते इति अत्र इतोपि चिन्तनीयमस्ति इत्येव अहं वदामि अपि च मृदङ्गादिध्वनिवत् मङ्गलम् इति च यत् कथयन्नस्ति ततः पूर्वमिदमपि कथयन्नस्ति निपातश्चाथ शब्दः नाम अयं निपातोऽपि वर्तते तत्र च कथयति मृदङ्गादिध्वनिवत् मङ्गलम् इति खलु तर्हि स्नानक्रियया एव तत्र सत्त्वं गम्यते परन्तु तदेव लिङ्गसङ्ख्याकारकान्वितत्वं गम्यते अथवा द्रव्यार्थत्वं गम्यते अद्रव्यार्थाश्चादयः इति खलु उच्यते अद्रव्यार्थाश्चादयः निपातसंज्ञकाः स्युः तर्हि नाम द्रव्यार्थत्वम् अथ स्नापयां बभूव इत्यादिषु गम्यते अद्रव्यार्थत्वं तु मृदङ्गादिध्वनिवत् मङ्गलं यदि स्वीक्रियते तदा गम्यमानं वर्तते एवम् अत्र सङ्गतिः कर्तव्या इति अधुना अहं चिन्तयन्नस्मि नाम अत्र साक्षात् लिङ्गसङ्ख्याकारकादि नाम यथावत् अर्थं पुरस्कृत्य समन्वयनं कर्तुं यदि क्लिष्टता अनुभूयेत तर्हि अद्रव्यार्थत्वं द्रव्यार्थत्वं वा इति पुरस्कृत्य तत्र प्रवर्तनीयं परन्तु अद्रव्यार्थत्वं नाम असत्त्वस्य च विषये अस्माभिः तत्र चादयो सत्त्वे इत्यत्र पठितमेव खलु पूर्वं संज्ञाप्रकरणे वा न वा अतः तत्रत्यः विषयः अपि अवधेयः तत्र अस्माभिः किमुक्तमासीत् चः आदिः येषान्ते चादयः गणपाठसिद्धाः निपाताः इत्यधिकृतं सत्त्वशब्देन द्रव्यमुच्यते द्रव्यासु व्यवसायेषु सत्त्वं द्रव्य असुव्यवसायेषु सत्त्वम् इत्यमरः लिङ्गसङ्ख्याकारकान्वितं द्रव्यं चाद्यर्थः समुच्चयादयः यदा चादिभिर्गम्यन्ते तदा लिङ्गाद्यन्विता न भवन्ति यदा तु समुच्चयादिशब्दगम्याः तदा लिङ्गाद्यन्विताः शब्दस्वाभाव्यात् न सत्त्वम् असत्त्वं द्रव्यत्वं तत्र वाचकतया विद्यमानाश्चादयः निपातसंज्ञकाः स्युः इति तत्र उक्तमस्ति खलु अतः तत्र अमरकोशे उक्तं वर्तते द्रव्यासु व्यवसायेषु सत्त्वम् इति द्रव्य असुव्यवसायेषु सत्त्वम् इति खलु तर्हि अत्र लिङ्गसङ्ख्याकारकान्वितं यद्द्रव्यम् इत्युक्तं तद्द्रव्यत्वमेव साक्षात् यदि पुरस्कृत्य प्रवर्तामहे तदा तथा सङ्गतिः न जायते नाम अथ स्नापयां बभूव इत्यत्र अथवा तदेव मृदङ्गध्वनादिवद्मङ्गलम् इत्यत्र निपातः च अथ शब्दः वर्तते निपातः तदा एव तस्य भवितुमर्हति यदा अद्रव्यार्थत्वं भवति आम् अस्तु तर्हि एतावत्तु अस्माभिः अत्र स्पष्टीकृतं मृदङ्गादिध्वनिवत् मङ्गलं यदा अथ शब्दद्वारा अत्र गृह्यमाणं वर्तते कस्मिंश्चित् प्रसङ्गे क्वचित् तदा तु तस्य अद्रव्यार्थत्वं वर्तते यदा तु यथाकुलाचारम् अवनीन्द्रजां पुरन्द्र अथ अवनीन्द्रजां पुरन्द्रिवर्गः स्नापयां बभूवताम् अत्र स्नापयां बभूव इत्यस्य मङ्गलस्नानं कारयामास अथ स्नापयां बभूव इत्यस्य मङ्गलस्नानं कारयामास इत्यत्र तु द्रव्यार्थत्वं गम्यते इति कृत्वा अपि अव्ययत्वम् अथ शब्दस्य भवति इति अलमे तावता चिन्तनेन अस्तु अग्रे उच्यते सुष्ठु स्वरभेदार्थः
पुनः पाठः नाम सुष्ठु इत्यस्य शब्दस्य प्रकृते स्वरभेदः भवतु इत्येतदर्थं पुनः पाठः कृतः भवति। नाम निपाताश्रितस्वरः अत्र भवतु एतदर्थं पुनः पाठः कृतः वर्तते इति भावः। सम्यक्। ततः अग्रे स्म इत्यपि अस्ति। कथयति अतीते पादपूर्णे च स्म इति यदव्ययं तद् अतीतार्थे भवति, पादपूर्णार्थे चापि भवति। समीचीनम्। तत्र कथयति अग्रे आदः इति कथयनस्ति, परन्तु अतीते अतीतार्थे वयं प्रयुञ्जामः खलु। सः छात्रः सम्यक् पठति स्म एवं रीत्या। अथवा अहं बाल्ये मित्रैः सह क्रीडामि स्म, एवं वा तत्र वक्तुं शक्यते। ततः कथयति पादपूर्णे च नाम पादपूर्णे अपि इदं भवति इति। आदः इत्यस्ति अग्रे। मूले स्म इति उक्त्वा एवम् आदः उपक्रमहिंसाकुत्सनेषु। उपक्रमार्थे भवति उपक्रमो नाम आरम्भः। हिंसा नाम तदेव विशेषः वैलेन्स् इति आङ्ग्लभाषायाम् उच्यते खलु। कस्यचित् उत्पीडनम् इति भावः, मनसा वाचा कर्मणा वा। कुत्सनेषु निन्दितार्थे अपि प्रयुज्यते। आदः इति इदम् अव्ययम्। पठनस्य आदः सौभाग्याय युष्माकं भवतु। नाम पठनस्य अयम् उपक्रमः अर्थात् आरम्भः, अथवा आदः पठतु अर्थात् आरम्भात् पठतु एवं रीत्यापि एतादृश उपक्रमार्थे अपि अत्र अस्य अव्ययस्य प्रयोगः भवितुम् अर्हति। अग्रे कथयति उपसर्गविभक्तिस्वरप्रतिरूपकाश्च आम्। अधुना तद् गणसूत्रम् आगतं, यस्य गणसूत्रस्य अस्माभिः इतः पूर्वं तत्र प्रकरणे कदाचित् श्रवणं कृतम्। अधुना च एषः नियमः एव अस्माभिः अत्र पठ्यमानः वर्तते। किं तत्र कथयति उपसर्गविभक्तिप्रतिरूपकाश्च इति सूत्रे, नाम अस्मिन् गणसूत्रे व्याख्याता अग्रे कथयति चादिगणसूत्रमेतत्। नाम इदं गणसूत्रं चादिगणे पठितमस्ति यद्भोः तदस्ति इति इत्यर्थः। कथयति उपसर्गप्रतिरूपकाः नाम सूत्रस्य अर्थं कथयन् अस्ति। अर्थकथनादपि पूर्वम् उपसर्गविभक्तिस्वरप्रतिरूपकाः इति एकं पदं वर्तते, च इति च अपरं पदं वर्तते, एवं खलु। ततः उच्यते उपसर्गाश्च विभक्तयश्च, नाम विग्रहं करोमि, उपसर्गाश्च विभक्तयश्च स्वराश्च, एवं खलु। तेषां प्रतिरूपकाः उपसर्गप्रतिरूपकाः। अस्तु, पश्यामः सूत्रार्थस्य पठनानन्तरमपि विग्रहे सङ्गतिः अस्ति वा असङ्गतिरस्ति वा इत्यपि विषयः स्फुटः भविष्यति। अग्रे उच्यते उपसर्गप्रतिरूपकाः विभक्त्यन्तप्रतिरूपकाः। प्रतिरूपकाः नाम तद्रूपसदृशाः। विभक्त्यन्तप्रतिरूपकाः नाम विभक्तिः यस्य अन्ते भवति। सुप् इति एतस्य विभक्तिः इति संज्ञा भवति। न सुबन्तस्यापि सत्यं सुप् इत्यस्य विभक्तिसंज्ञा भवति, तिङ् इत्यस्यापि विभक्तिसंज्ञा भवति। तदिदं पूर्वं पठितं वर्तते सम्यक्। तर्हि विभक्त्यन्तप्रतिरूपकाः अच् प्रतिरूपकाश्च
स्वराः, स्वर अर्थात् अच्, अच् प्रतिरूपकाश्च चादिगणे पाठ्याः इत्यर्थः। एवं खलु? नाम तादृश अव्ययशब्दाः अपि अत्रैव चादिगणे पठनीयाः। चादिगणे पाठसामर्थ्यात् तेषाम् अव्ययत्वं वक्तव्यम् इति भावः। सम्यक्। अग्रे कथयति, तत्र उपसर्गप्रतिरूपकम् उदाहरति इति। उपसर्गप्रतिरूपकम्, उपसर्गवत् यद्दृश्यते अथवा तस्यैव रूपभूतं यद्वर्तते तस्य अपि तत्र अव्ययसंज्ञा भवति इति तत्सम्बद्धम् उदाहरणम् अत्र कथयति इति भावः। किमुदाहरणं दत्तम् इति चेत् अवदत्तम् इति। तत्र तदेव उपसर्गप्रतिरूपकम् अस्ति खलु इदं, तदेव कथयति अत्र अव इति उपसर्गप्रतिरूपकं न तु उपसर्गः। एवं खलु कथयति। ततश्च अच उपसर्गात्तः इति तो न भवति, नाम तकारः न भवति। तादेशे तु अवदत्तं नैव, तादेशे तु अवत्तम् इति भवति। तत्र इदं सूत्रं यदि पश्यामः, अच उपसर्गात्तः तदा ज्ञायते। किमुच्यते? अजन्तात् उपसर्गात् परस्य दा इत्यस्य घोः नाम घूसंज्ञकस्य अचः तः स्यात्, नाम तकारः स्यात् तादौ किति इत्युच्यते। अतः तथा चेत् अवत्तम् इति रूपं स्यात्, परन्तु अत्र उपसर्गः नास्ति वस्तुतः, परन्तु उपसर्गप्रतिरूपकम् अस्ति। नाम उपसर्गवत् दृश्यते तत्, यथा उपसर्गः भवति तद्वत् तस्य रूपं भवति, परन्तु उपसर्गस्तु न भवति। एवमेव उपसर्गविभक्तिप्रतिरूपकः इत्युक्तं खलु, उपसर्गविभक्तिस्वरप्रतिरूपकाः, एवं खलु, उपसर्गविभक्तिस्वरप्रतिरूपकाः। एवमेव विभक्तिवत् दृश्यन्ते, विभक्तिस्तु न भवति तत्र। स्वरवत् दृश्यन्ते, स्वरस्तु तत्र न भवति। एतादृशाः शब्दाः अव्ययरूपाः ये सन्ति तेषामपि अत्र चादिगणे अन्तर्भावः कर्तव्यः इति भावः। सम्यक्। तदेव अत्र उक्तं, तादेशे तु अवत्तम् इति, नाम अवदत्तम् इत्यत्र अव इति तत्र उपसर्गविभक्तिप्रतिरूपकं भवति इति भावः। उपसर्गप्रतिरूपकं भवति इति भावः। एवं खलु, नाम यस्य दानं कृतं भवति तद् अवदत्तम् इत्युच्यते। एवं खलु। अग्रे वाक्यप्रयोगस्तु द्रष्टव्यः, कर्तुमपि शक्यते। कथं तत्र वाक्यं प्रयुक्तं स्यात् इति चेत्, अयं धनराशिः अवदत्तम्, अस्य दानं कृतं वर्तते इति। तत्र धनराशिः पुंसि स्यानाम, परन्तु अवदत्तम् इति तु अव्ययम् अस्ति इति कृत्वा तस्य तु स्वरूपं तथैव भवति। अग्रे किं कथयति, अहंयुः इति। अवदत्तमिति एकम् उदाहरणं प्रदत्तम्, अहंयुः। तर्हि इदानीं व्याख्याता कथयति, अहमिति सुबन्तप्रतिरूपकम् अहङ्कारे इति। वस्तुतः अस्मत् शब्दस्य प्रथमाविभक्तेः एकवचने अस्माभिः अहम् इति रूपं पठितं खलु पूर्वं, तन्नेदं तत् इदं नास्ति। तो अहङ्कारार्थे सुबन्तं नाम सुबन्तवत् दृश्यते। तत्र विभक्ति इत्यनेन अत्र विभक्त्यन्तं किमपि पदं विवक्षितम् अस्ति गणसूत्रे, उपसर्गविभक्तिस्वरप्रतिरूपकम् इत्यत्र।
तर्हि अहमिति अहङ्कारे वर्तते अव्ययं कथयति। तर्हि अहं युः इति कथं सिद्धं तदेव कथयति। अहं शुभमोर्युस् इति मत्वर्थीयो युस्। मत्वर्थे युस् इति प्रत्ययः तद्धितेषु अस्माभिः पठिष्यते। तत्प्रत्ययस्य विधानेन अहं युः इति रूपम् अत्र सिद्धं भवति। सम्यक् अग्रे उच्यते। अत्र अहम् इति न अस्मच्छब्दस्य प्रथमा एकवचनं तदेव कथयति। तथा सति नाम यदि तथा स्यात् प्रत्ययोत्तरपदयोश्चेति मपर्यन्तस्य मदादेशे मज्जुरित्यापत्तेः सूत्रं पठिष्यते। नैव सूत्रं पठितमेव खलु अस्माभिः। प्रत्ययोत्तरपदयोश्च एवं किल पठितम् इति युष्मदस्मच्छब्दनिरूपणावसरे प्रत्ययोत्तरपदयोश्च इति सूत्रं पठितं वा अथवा प्रकरणान्तरे पठितस्य स्मरणमायाति। प्रत्ययोत्तरपदयोश्च तत्र सिद्धान्तकौमुदी अत्र द्रष्टुं शक्यते। प्रत्ययोत्तरपदयोश्च आम् इदं सूत्रं पठिष्यते, अग्रे पठिष्यते। त्वदीयः मदीयः इत्यादि रूपसाधनवेलायां पठिष्यते। कस्मिंश्चित् प्रसङ्गे पूर्वम् अस्य चर्चा कृता इति स्मरन् अस्मि। युष्मदस्मच्छब्दनिरूपणावसरे भवतु। आम् ततः इति तदेव विभक्तिप्रतिरूपकत्वस्य एकम् उदाहरणं सुबन्तविभक्तिप्रतिरूपकस्य एकम् उदाहरणं प्रदत्तम्। ततः अग्रे अस्ति एतदवगतं खलु। प्रत्ययोत्तरपदयोश्चेति मपर्यन्तस्य मदादेशः मत् इति आदेशः अहम् अस्मद् शब्दे। तर्हि मत् युस् तकारस्य दकारे मद्युस् इति रूपम् अनिष्टं लभ्येत, परन्तु रूपं तु अपेक्षितम्। अहंयुः इति एवं किल। विभक्तिप्रतिरूपकस्य अन्यथा इदानीं तिङन्तविभक्तिप्रतिरूपकस्य उदाहरणं दीयते अग्रे। किम् अस्ति क्षीर कथं विग्रहः उच्यते। अस्ति क्षीरं यस्याः इति बहुव्रीहिः एवं खलु कथयति। अत्र अस्ति इति तिङन्तप्रतिरूपकम् अव्ययम् वा न वा। तिङन्तप्रतिरूपकम् इदम् अव्ययं भवति। नाम अस् धातोः लटितिपि अस्ति इति रूपं भवति खलु अस्भुवि इति, परन्तु तद्वत् इदं श्रूयते, परन्तु तिङन्तम् इदं नास्ति, तिङन्तप्रतिरूपकम् इदं वर्तते। तद्वत् दृश्यते, परन्तु तन्नास्ति, तिङन्तं तु नास्ति। तदेव कथयति। अस्ति इति तिङन्तप्रतिरूपकम् अव्ययं न तु तिङन्तं। तथा सति बहुव्रीह्यनुपपत्तेः। तथा चेत् बहुव्रीहिसमासः एव न स्यात्। कथयति। अनेकमन्यपदार्थे इति बहुव्रीहिविधौ सुबित्यनुवृत्तेः। नाम बहुव्रीहिः सुपामेव भवति, नाम सुबन्तानामेव बहुव्रीहिः भवति वा न वा। तिङन्तानां तु बहुव्रीहिः न भवति। अतः पूर्वोत्तरपदयोर्मध्ये किञ्चन तिङन्तं भवति इति न भवति। वेदे क्वचित् भवति। तत्रापि समासान्तरेषु एव तत्र अस्माभिः पठिष्यते अग्रे अव्ययं विभक्ति इत्यत्र। अनुच्चलत् पर्यभूषयत् इत्यादिषु, अनुव्यचलत् पर्यभूषयत् इत्यादिषु भवति क्वचिदेव। एवं खलु। सम्यक्। ततः अग्रे कथयति। एवञ्च बहुव्रीहिविधौ आम् अस्ति इति अव्ययत्वं यदि स्वीक्रियते तदा तु बहुव्रीहिः भवितुमर्हति। यतोहि अव्ययानां सुबन्तत्वं भवति, सुबुत्पत्तिः तत्र भवति, परन्तु अव्ययादात् सुपः इत्यनेन लोपः भवति। सोऽपि लोपः वक्ष्यते अग्रे। कथयति। एवं बहुव्रीहिविधौ अस्ति क्षीरा इत्युपसङ्ख्यानमिति वार्तिकं न कर्तव्यमिति अनेकमन्यपदार्थे सूत्रे भाष्ये स्पष्टम्। अस्ति क्षीरेत्युपसङ्ख्यानम् इति न वक्तव्यम्। अत्र बहुव्रीहिसमासाय
वार्तिकं पृथक्तया कर्तव्यमिति नास्ति। कुतः? यतोहि अस्ति इति पृथक् पदमेव खलु अस्ति अधुना अस्माकं सविधे अव्ययप्रतिरूपकं। तिङन्त एवं तत्र तिङन्तविभक्तिप्रतिरूपकम् अव्ययमेव खलु इदं वर्तते। अतः तदर्थं नाम अस्ति इत्यनेन क्षीर इत्यस्य बहुव्रीहिसमासार्थम् अस्ति क्षीरेत्युपसङ्ख्यानम् इति वार्तिकं नैव कार्यम् अपेक्षा नास्ति इति भाष्ये स्पष्टीकृतं वर्तते इति भावः। सम्यक्। ततः स्वरप्रतिरूपकान् उदाहरति। इदानीं तदेव उपसर्गप्रतिरूपकस्य अवदत्तमिति उदाहरणं दृष्टं। विभक्तिप्रतिरूपकस्यापि विभक्तिरूपकत्वेन सुबन्तविभक्तिरूपकत्वेन अहङ्युः इति उदाहरणं दृष्टं। तिङन्तविभक्तिप्रतिरूपकत्वेन तत्र अस्ति क्षीरा इति उदाहरणं दृष्टम्। अधुना स्वरप्रतिरूपकत्वेन उदाह्रियते। नाम स्वरवत् दृश्यन्ते परन्तु स्वरास्तु न भवन्ति। एवं खलु? तदेव अ इति अस्ति आदौ। अ इत्यादिना कथयति असम्बोधने अग्रे अस्ति आ वाक्यस्मरणयोः। अ राम, अ कृष्ण अथवा अ तावदेव सम्बोधनाय प्रयुज्यते। आ इति वाक्यस्मरणयोः। वाक्यस्मरणयोरङित् अयम् अङित् आ वाक्यस्मरणार्थे प्रयुज्यते। तच्च अस्माभिः पूर्वं निपात एकाजनाङ् इत्यत्र प्रत्युदाहरणत्वेन ओषणम् इत्यत्र पठितमासीत्, भवन्तः स्मरेयुः। अग्रे अस्ति इ सम्बोधनजुगुप्सा विस्मयेषु खलु? सम्बोधने अपि भवति, जुगुप्सार्थे अपि भवति, विस्मयार्थे अपि भवति। इ राम एवमपि क्वचित् अथवा केवलम् इ एवं सम्बोधनं कर्तुमपि अस्ति। अग्रे कथयति इ उ ऊ ए ऐ ओ औ इति सप्तकं सम्बोधने मूले प्रदत्तमस्ति खलु। सप्तस्वराः एते, सप्तस्वरप्रतिरूपकाः एते शब्दाः अथवा एतानि अव्ययानि सम्बोधने एव वर्तन्ते। तत्र तत्र लोके एतानादाय वयम् अधुनापि पश्यामः। ओ ए औ ऊ उ ई एवं खलु? अतः स्वरप्रतिरूपकाणि इमानि अव्ययानि सम्बोधनार्थे अपि प्रयुज्यन्ते। अग्रे वर्तते पशु, सम्यक् अर्थे इति। भवान् पशु पठति कोऽपि श्रुत्वा आदौ भ्रमं प्राप्नुयात्। किं भोः, अहं नपुंसकलिङ्गे विद्यमानः कश्चन शब्दः पशु, तस्य द्वितीयान्तत्वेन मम कृते इदम् उच्यमानमस्ति वा इति भ्रमः स्यात्, यः न जानीयात् यत् एवम् अव्ययत्वमपि अस्ति। इदं भिन्नम् आरब्धम् अधुना पशु इति, एवं खलु? स्वरप्रतिरूपकाणां तु विषये उक्तमेव, एवं किल? पशु अर्थात् सम्यक् अर्थे इत्युक्तमेव। ततः शुकम् इत्यपि अस्ति शैघ्र्यार्थे। कृपया शुकम् आगच्छतु, शीघ्रम् आगच्छतु इति वा। यथा कथा च इत्यपि अस्ति। सङ्घातो यमानादरे, अनादरार्थे अयं सङ्घातः नाम समूहः, नाम यथा कथा च एतद् अव्ययत्रयस्य अयं सङ्घातो नाम समूहः अनादरे वर्तते इति भावः। सम्यक्। ततः अग्रे पाट् प्याट् अङ्ग नैव पाट् प्याट् अङ्ग है हे भोः अये एते सप्तसम्बोधने। अये इत्यपि अस्ति, ऐ इत्यपि अस्ति खलु, तत्पूर्वं नागतं, तदपि वक्तव्यम्। अग्रे कदाचित् आगच्छेत्, पश्यामः। सम्बोधने भवन्ति पाट् प्याट् अङ्ग है हे भोः अये
एतेषां स्वातन्त्र्येणापि प्रयोगः भवति, किञ्च केषाञ्चन सम्बोधने नाम उच्चार्य तेन नाम्ना सह अपि भवति। यथा हे राम, पाठ राम, प्याट राम, है कृष्ण, हे सीते, एवं रीत्या। अग्रे कथयति द्यहिंसा प्रतिलोम्य पादपूरणेषु इति। द्य इति अस्ति, द्य हिंसार्थे प्रयुज्यते। द्यविदधाति, हिंसां करोति, अथवा समस्तपदेन अस्य प्रयोगः वाङ्मयस्य अथवा द्रष्टव्यं। तथा प्रसिद्धिः नास्ति, अद्यतनसंस्कृतलोके प्रसिद्धिर्नास्ति, तथापि अस्ति इदमपि अव्ययं। प्रातिलोम्यार्थे अपि वर्तते, विपरीतक्रमविशेषः। पादपूर्णे, पादस्य नाम श्लोकस्य पादः अस्माभिः पूर्यते खलु, तत्र क्वचिदेव अन्ते अथवा क्वचित् मध्ये अस्य उपयोगः कर्तुं शक्यते। विषु नानार्थे भवति। विषुजनाः अत्र आगताः वर्तन्ते। विषुविषयं कथयामि, अर्थात् नानाविषयान् विषुविषयान् अहं कथयामि, अर्थात् नानाविषयान् अहं कथयामि, एवं प्रयोगः भवितुमर्हति वा इति द्रष्टव्यम्। एकपदे इत्यस्ति, अकस्मात् इत्यर्थे। इदमव्ययम् अकस्मादर्थे भवति, एवं खलु। कुतः एकपदे भवान् आगतः? अहम् एकपदे राष्ट्रपतिमहोदयं दृष्टवान्, अथवा अहम् एकपदे वने सिंहं दृष्टवान्, एवं खलु। ततः युत् इत्यस्य अग्रे कुत्सायाम् इति। युत् इति कुत्सायां प्रयुज्यते। कुत्सा अर्थात् निन्दाविशेषः तत्र, अथवा असामीचिन्यम् अथवा असम्यक्त्वं, निन्दा इत्येव वस्तुतः कुत्सा। तर्हि रावणस्य व्यवहारः युत्, नाम कुत्सितः व्यवहारः इत्यर्थः। युत् न व्यवहर्तव्यम् इति वा वक्तुं शक्नुमः। अग्रे आत इतोऽर्थे, आतः इत्यपि अस्ति। कस्मिन् अर्थे? इतः इत्यस्मिन् अर्थे। इतः इति अव्ययं भवति खलु। अहम् इतः नगरं गच्छामि, नाम अस्मात् स्थानात् नगरं गच्छामि। अहम् आतः नगरं गच्छामि इति वा वक्तुं शक्यं। कथयति चादिरप्याकृतिगणः, नाम चादिः अयं गणः अपि आकृतिगणः वर्तते, नाम तदेव एवं जातीयानि अन्यानि अपि अव्ययानि अत्र अन्तर्भावयितुं शक्यानि इति भावः। सम्यक्। अग्रे कथयति यत् तत् द्वयं हेतौ इति, नाम आकृतिगणसामर्थ्यात् अन्यानि अपि कानिचन अव्ययानि व्याख्यात्र तत्र परिगण्यमानानि वर्तन्ते। यत् तत् द्वयं हेतु, नाम एतद्द्वयं हेतौ, नाम कारणार्थे भवति। हेतुः नाम कारणम्, एवं खलु। अतः अहं वदामि यत् तत् ध्यानेन शृणोतु, अथवा यत् राजा तत् प्रजायाः पालकः इति किमपि, अथवा युगपद् अनयोः प्रयोगः, नाम यत्र यत् इति उपस्थितं तत्र तदपि भवत्येव इति द्रष्टव्यम्। द्वयं हेतौ इति तु उक्तं, परन्तु युगपत्प्रयोगः वा अथवा पृथक् पृथक् प्रयोगः वा अपि वाङ्मये कथं व्यवहारः, यद्यपि वयमेव वाक्येषु बहुधा व्यवहरामः, परन्तु कदाचित् तत्र एवं मतिः भवति, नपुंसकलिङ्गत्वेन व्यवह्रियते मया, अथवा क्वचित्
सामान्य नपुंसकत्वेन अथवा क्रियाविशेषणत्वम् आश्रित्य वा प्रयुज्यते इति भाति खलु। कारणार्थे अपि कारणार्थे अनयोः अव्ययत्वम् अस्ति इत्यपि अस्माभिः मनसि कृत्य व्यवहारः कर्तव्यः। अस्तु, इतः अग्रे आकृतिगणत्वात् तत्र केषाञ्चन अन्येषामपि निवेशं कुर्वन्नस्ति ग्रन्थकारः। तं विषयं वयम् अग्रे पठिष्यामः। अद्यतनपाठः अत्रैव उपसंह्रियते। मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च अव्ययप्रकरणस्यास्य चतुर्थः एषः पाठः अस्माकं क्रमे सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।